नमस्कारः सर्वेभ्यः। इदानीं मङ्गलश्लोकेन अहम् आरम्भं करोमि। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। सर्वेषामपि अस्यां कक्षायां स्वागतम्। वयम् इदानीं रामायणस्य एकं प्रकरणं स्वीकृत्य पठामः। अत्र वाल्मीकिरामायणादेव एषः भागः स्वीकृतः। तत्र वाल्मीकिरामायणे यथा वयं जानीमः आदौ बालकाण्डं, ततः परम् अयोध्याकाण्डं, तत्पश्चात् अरण्यकाण्डम् इत्येवं क्रमेण तत्र भवन्ति। तत्र अयोध्याकाण्डे एतत् प्रकरणं भवति। कस्मिन् सन्दर्भे एतत् प्रकरणम् आगच्छति इत्युक्ते तत्र रामः वने अस्ति, पितुः आज्ञां परिपालयितुं रामः वनं गच्छति। यदा भरतः जानाति रामः वनं गतवान् अस्ति, तथा एव दशरथः अपि दिवङ्गतः। इदानीं भरतः चिन्तयति वनं गत्वा रामम् अयोध्यां प्रति आनयामि इति। तथा सः गच्छति वनं गत्वा भवान् अयोध्यां प्रति आगच्छतु इति तत्र निवेदयितुम् इच्छति। यदा रामः भरतं पश्यति तदा तम् उद्दिश्य कानिचन वाक्यानि वदति। आदौ कुशलप्रश्नं करोति, ततः परं भरतम् उद्दिश्य कानिचन वाक्यानि वदति। ते विषयाः राजनीतिसम्बद्धाः सन्ति। इत्युक्ते कश्चित् राजा कथं राज्यपालनं कुर्यात् इति विषये एते श्लोकाः सन्ति। एषः सर्गः कच्चित् सर्गः इत्येव प्रसिद्धः। किमर्थम् इत्युक्ते एतस्मिन् श्लोके कच्चित् कच्चित् इति अयं शब्दः पुनः पुनः आगच्छति। कच्चित् इत्युक्ते खलु इति, एवं खलु इति, तस्मिन् अर्थे विद्यमानम् अव्ययं कच्चित् इति। अस्मिन् सर्गे 80 समीपे श्लोकाः सन्ति, प्रायः 670 इति मन्ये श्लोकाः सन्ति। श्लोकाः सर्वेपि वस्तुतः अतीव सरलाः, भाषादृष्ट्या किमपि काठिन्यं नास्ति। तत्र प्राचीनकाव्यम् आदिकाव्यं वस्तुतः ऋषिभिः लिखितं यत्किमपि भवतु तत् भाषादृष्ट्या तु अत्यन्तं सरलमेव भवति। कदाचित् विषयदृष्ट्या गहनं स्यात्, प्रौढं स्यात्, किन्तु भाषादृष्ट्या सरलमेव भवति। येन केनापि ऋषिणा लिखितं, वाल्मीकिना स्यात्, व्यासेन वा स्यात्, येन केनापि ऋषिणा रचितं यत्किमपि भाषादृष्ट्या सरलं भवति। तथैव रामायणमपि, रामायणस्यापि भाषा अतीव सरला। अत्र वयम् एकैकं श्लोकं स्वीकृत्य तस्य अर्थम् अवगन्तुं प्रयत्नं कुर्मः। एकैकस्यापि शब्दस्य अर्थम् अहं वदामि। यत्र अपेक्षितं तत्र किञ्चित् अधिकं विवरणमपि करोमि। इत्युक्ते भाषादृष्ट्या यत्र अपेक्षितं तत्र किञ्चित् अधिकमपि विवरणं करोमि। किन्तु अन्यथा अन्ते यदि भवतां सन्देहाः सन्ति चेत् अन्ते प्रष्टुमपि शक्नुवन्ति, चिन्ता नास्ति। श्लोकाः अनुष्टुप् छन्दसि सन्ति, सरलाः सन्ति इति कारणेन वयम् एकस्यां कक्षायाम् अधिकान् श्लोकान् वयं पठितुं शक्नुमः इति मम चिन्तनम्। अन्यत् किमपि वक्तव्यमस्ति चेत् अहं मध्ये मध्ये वदामि। अत्र एषः 100तमः सर्गः अस्ति अयोध्याकाण्डे। अयोध्याकाण्डे वस्तुतः 8,100 सर्गाः सन्ति। तत्र इत्युक्ते अयोध्याकाण्डस्य प्रायः अन्तिमः घट्टः इति वक्तुं शक्यते। एतदनन्तरं तयोः रामभरतयोः संवादः इदानीं प्रचलति अस्मिन् सर्गे। ततः परन्तु साक्षात् तत्र रामः अहं नागच्छामि इति वदति, भरतम् अयोध्यां प्रति प्रेषयति इत्येषः प्रसङ्गः भवति। अतः वयम् अत्र इदानीम् आरम्भं कुर्मः। एकैकं श्लोकं पठित्वा अहम् अर्थविवरणं करोमि।
विवरणं तु पूर्णतया संस्कृते एव भवति, यथा पूर्वासु कक्षास्वपि एवमेव आसीत्। अस्यां कक्षायामपि सम्पूर्णतया विवरणं संस्कृते भवति। कदाचित् मध्ये आङ्ग्लपदम् अथवा किमपि मध्ये कदाचित् वदेयं, किन्तु 99% संस्कृते भवति। जटिलं चीरवसनं प्राञ्जलिं पतितं भुवि ददर्श रामो दुर्दर्शं युगान्ते भास्करं यथा। अत्र इदानीं प्रसङ्गः अस्ति, रामं द्रष्टुं भरतः आगतः अस्ति। आगत्य रामस्य पुरतः आगत्य साष्टाङ्गप्रणामं करोति। दुःखतप्तः अपि अस्ति। तं दृष्ट्वा इदानीं रामः किं वदति इति अत्र विचारः। जटिलं चीरवसनं प्राञ्जलिं पतितं भुवि ददर्श रामो दुर्दर्शं युगान्ते भास्करं यथा। जटिलं चीरवसनं प्राञ्जलिं भुवि पतितं भरतं रामः ददर्श। कीदृशः? दुर्दर्शं। दुर्दर्शम् इत्यपि तस्य एकं विशेषणम्। एतादृशं भरतं रामः ददर्श इति। भरतः रामेण कथं दृष्टः इति चेत् जटिलः आसीत्। जटिलः इत्युक्ते वयम् अस्माकं प्रादेशिकभाषासु जटिलः इत्यस्य अतीव कठिनः इत्यर्थे प्रयोगं कुर्मः, किन्तु अत्र जटिलः इत्युक्ते जटावान् इति। यः जटां बद्धवान् सः जटिलः इति। जटा अस्य अस्ति इति जटिलः इति तस्मिन् अर्थे अयं शब्दः। वस्तुतः राजानः सम्यक् केशान् कर्तयित्वा अथवा केशं सम्यक् तत्र केशस्य प्रसाधनं कुर्वन्ति, किन्तु वस्तुतः भरतः इदानीं राजा अस्ति, तथापि सः जटां बद्धवान् अस्ति। तादृश्यां स्थितौ भरतः अस्ति। चीरवसनः इत्युक्ते सोऽपि वल्कलं धृतवान् अस्ति। यथा वनवासिनः धरन्ति, यथा रामः धृतवान् अस्ति, तापसवेषः एषः भवति। इत्युक्ते तत्र वृक्षस्य या त्वक् भवति तत् तत्र लघुकृत्य, अर्थात् तत् इतोपि तनु यथा स्यात् तथा कृत्वा वल्कलस्य निर्माणं कुर्वन्ति। सामान्यतः तापसाः अथवा मुनयः तदेव धरन्ति। रामः लक्ष्मणश्च तदेव धृतवन्तौ, यतोहि तौ वनवासं कुरुतः। भरतस्यापि वेषः तादृशः एव आसीत्, चीरवसनः। चीरः एव वसनं यस्य, सः चीरवसनः। इत्युक्ते चीरं धृतवान्, अर्थात् वल्कलं धृतवान् अस्ति। प्राञ्जलिः अस्ति सः। प्राञ्जलिः इत्युक्ते अञ्जलिं बद्धवान् अस्ति। अञ्जलिम् इत्युक्ते हस्तद्वयं योजयित्वा स्थितवान् अस्ति। भुवि पतितं, भुवि पतितः अस्ति इत्युक्ते रामस्य साष्टाङ्गं नमस्कारं कर्तुं तत्र भुवि पतितवान्। दुर्दर्शः, सः पुनः कीदृशः अस्ति? दुर्दर्शः अस्ति। दुर्दर्शः इत्युक्ते दुःखेन द्रष्टुं शक्यः, इत्युक्ते अतीव कष्टेन द्रष्टुं शक्यः। इत्युक्ते यस्य दर्शनेन दुःखं जायते तादृशः इति। इत्युक्ते तस्य भरतस्य स्थितिः तादृशी आसीत्। इत्युक्ते द्रष्टुमेव तत्र दर्शनेनैव अतीव दुःखं जायते स्म, अतीव कष्टेन द्रष्टव्यम् आसीत्। तादृशी स्थितिः तस्य भरतस्य आसीत्। तादृशं दुर्दर्शं तं रामः ददर्श। रामः तं दृष्टवान्। ददर्श इति पश्यति इत्यस्य लिट्लकाररूपं। ददर्श, ददृशतुः, ददृशुः इति। दृष्टवान् इत्यर्थः। कथं सः दृश्यते स्म इति चेत् युगान्ते भास्करं यथा। युगान्ते भास्करः यथा निस्तेजः भवति, प्रभाहीनः भवति। भास्करः इत्युक्ते सूर्यः। युगान्ते यथा भास्करः प्रभाहीनः भवति, निस्तेजः भवति, तादृशः भरतः आसीत्। तादृशं भरतं रामः ददर्श, रामः दृष्टवान्। जटिलं चीरवसनं प्राञ्जलिं पतितं भुवि ददर्श रामो दुर्दर्शं युगान्ते भास्करं यथा।
कथञ्चिदभिविज्ञाय विवर्णवदनं कृशं भ्रातरं भरतं रामः परिजग्राह पाणिना। कथञ्चित् अभिविज्ञाय, इदानीं रामः तं भरतं कथञ्चित् अभिविजानाति। अभिविजानाति इत्युक्ते कथञ्चित् तं सः भरतः इति अवगच्छति, ऐडेण्टिफै करोति इत्यर्थः। अभिविजानाति इत्युक्ते अत्र ऐडेण्टिफै करोति इत्युक्ते एषः भरतः इति सः अवगच्छति। भरतः इति कथं तथा कष्टेन अवगच्छति? कथञ्चित् अभिविज्ञाय इति। कथञ्चित् इत्युक्ते महता प्रयासेन, इत्युक्ते आदौ एषः भरतः इति तेन न ज्ञातं, कथञ्चित् सः ज्ञातवान् इति। कथं तथा कष्टेन ज्ञातवान् इत्युक्ते वयं जानीमः तत्र पूर्वतनकथां। तत्र भरतः वस्तुतः मातुलगृहे आसीत्, इत्युक्ते कैकेय्याः मातृगृहे। तत्र भरतः आसीत्, शत्रुघ्नोऽपि तत्र आसीत्। इत्युक्ते बहोः कालात् भरतं रामः न दृष्टवान्। तेन कारणेन अपि च इदानीं भरतस्य स्थितिरपि तादृशी अस्ति। वस्तुतः भरतः सर्वदा यस्यां स्थितौ भवति तस्यां स्थितौ इदानीं नास्ति। भरतस्य कोऽपि राजवेषः नास्ति। राजवेषः तु दूरे तिष्ठतु नाम, सामान्यतः क्षत्रियोचितः वेषः अपि नास्ति। इदानीं भरतोऽपि तापसवेषं धृतवान् अस्ति। तस्य केशाः अपि विकीर्णाः सन्ति, जटाबन्धनमपि कृतवान्। एतेन कारणेन एषः भरतः इति झटिति न ज्ञातवान् रामः, किन्तु क्रमेण कथञ्चित् ज्ञातवान्। एवञ्च कथञ्चित् एषः भरतः इति अभिविज्ञाय ज्ञात्वा विवर्णवदनं कृशं। किमर्थं कथञ्चित् तेन ज्ञातव्यम् अभवत् इति चेत् सः विवर्णवदनः आसीत्। तस्य वदनं कान्तिहीनम् आसीत्, वर्णविहीनम् आसीत्। तथैव सः कृशः आसीत्। आहारादिसेवनं प्रायः बहु कालात् सम्यक् न कृतवान् स्यात्, तेन कारणेन कृशः आसीत्। तादृशं भ्रातरं भरतं रामः पाणिना प्रतिजग्राह। पाणिना हस्तेन सः प्रतिजग्राह। प्रतिजग्राह इत्युक्ते गृहीतवान्। भरतं रामः हस्तेन गृहीतवान्। प्रतिजग्राह इत्युक्ते प्रतिगृह्णाति इति लट्लकारे क्रियापदं भवति। एषः लिट्लकारप्रयोगः। अत्र सहजतया रामायणे वयं क्रियापदानि यदा पश्यामः तदानीम् अधिकान्यपि क्रियापदानि लिट्लकारे भवन्ति। लिट्लकारः वस्तुतः परोक्षभूते भवति। इत्युक्ते वयं यत् न दृष्टवन्तः, पूर्वं प्रवृत्तं वयमपि न दृष्टवन्तः, तस्य उल्लेखः यदा क्रियते तदा तत्र लिट्लकारस्य प्रयोगं कुर्वन्ति। रामायणे तु वयम् आधिक्येन लिट्लकारं पश्यामः। एषोऽपि लिट्लकारप्रयोगः अस्ति। प्रतिगृह्णाति इत्यस्य लिट्लकारः प्रतिजग्राह इति। इत्युक्ते तं भरतं गृहीतवान्, गृहीत्वा तम् उन्नीतवान्। अनन्तरं किं करोति पश्यामः। आघ्राय रामस्तं मूर्ध्नि परिष्वज्य च राघवम् अङ्के भरतमारोप्य पर्यपृच्छत सादरम्। आघ्राय रामः तं मूर्ध्नि। रामः तं मूर्ध्नि आघ्राय इत्युक्ते तस्य शिरसि आघ्राणं कृत्वा। मूर्ध्नि आघ्राय इत्युक्ते शिरसि आघ्राय, तस्य शिरसः आघ्राणं कृत्वा परिष्वज्य। परिष्वज्य इत्युक्ते आलिङ्गनं कृत्वा। परिष्वजति इत्युक्ते आलिङ्गनं करोति इति। परिष्वजते इत्यपि अस्ति, प्रायः आत्मनेपदी इति चिन्तयामि। परिष्वजते इति तस्य ल्यप् प्रत्ययान्तं रूपं परिष्वज्य इति। परिष्वज्य च राघवम्। राघवः इत्युक्ते वस्तुतः रघुकुलस्य प्रमुखः इत्यर्थः। वस्तुतः रामोऽपि राघवः एव। राघवः इति प्रसिद्धप्रयोगः वस्तुतः रामम् उद्दिश्य एव क्रियते सर्वत्र। किन्तु अत्र इदानीं राजा तु भरतः अस्ति।
तेन कारणेन भरतमुद्दिश्य राघवम् इति पदं प्रयुक्तम्। इत्युक्ते राघवम् इत्युक्ते भरतम्। एवं रीत्या परिष्वज्य आलिङ्ग्य तस्य मूर्ध्नि आधाय आघ्राय भरतम् अङ्के आरोप्य अङ्के तम् उपवेश्य सादरं पर्यपृच्छत। सादरम् इत्युक्ते अत्र आदरः इत्युक्ते प्रीत्या इति। सादरम् इत्युक्ते सप्रेम इत्युक्ते प्रीत्या आदरेण पर्यपृच्छत परिप्रष्टुम् आरब्धवान्। परिपृच्छति इत्युक्ते बहून् प्रश्नान् पृच्छति। तत्र एकस्य अनन्तरम् एकम् इत्येवं बहून् प्रश्नान् पृच्छति इत्यर्थः। अत्र तु परिपृच्छते इति आत्मनेपदीप्रयोगः कृतः। अत्र अस्माभिः एतदपि ज्ञातव्यम्, इदानीं वयं रामायणं पठन्तः स्मः इति कारणेन पूर्वं यदा महाभारतं पठितवन्तः तत्रापि एवमेव, रामायणेपि एवमेव भवति। बहवः आर्षप्रयोगाः भवन्ति। अस्माभिः एतत् न चिन्तनीयं यत् अत्र यः प्रयोगः कृतः एतं प्रयोगं यथावत् वयमपि कर्तुं शक्नुमः इति अस्माभिः न चिन्तनीयम्। वयम् इदानीं संस्कृते यं प्रयोगं कुर्मः सः प्रयोगः पाणिनीयः प्रयोगः भवति। पाणिनीयः प्रयोगः इत्युक्ते पाणिनिः यदा व्याकरणनियमान् कृतवान् तत्पश्चात् वररुचिः पतञ्जलिः इत्येवम् एते सर्वेपि तत्र व्याकरणस्य नियमान् कृतवन्तः। शब्दानां साधुत्वं वक्तुं ते बहून् नियमान् उक्तवन्तः। तान् नियमान् अनुसृत्य वयं यं प्रयोगं कुर्मः ते वस्तुतः पाणिनीयाः प्रयोगाः। अतः अस्माभिः करणीयाः प्रयोगाः वस्तुतः पाणिनीयप्रयोगाः भवन्ति। किन्तु अत्र विद्यमानाः प्रयोगाः अपाणिनीयाः सन्ति। अपाणिनीयाः इत्युक्ते पाणिनिनियमात् बहिर्भूताः इत्युक्ते अपशब्दाः इति वयम् एतत् न परिगणयामः। किमर्थम् इत्युक्ते एषः वाल्मीकिः पाणिनेः पूर्वकालीनः। वाल्मीकिः पाणिनेः अपेक्षया अपि इतोपि प्राचीनः अस्ति। व्यासः अपि पाणिनेः अपेक्षया प्राचीनः। अतः तेषां सर्वेषां प्रयोगः आर्षप्रयोगः इति उच्यते। आर्षप्रयोगं वयं तत्र यथावत् पठितुं शक्नुमः। किन्तु अस्माभिः यदा प्रयोगः करणीयः तदा पाणिनीयप्रयोगः एव करणीयः। अत्र परिपृच्छति इति शब्दः यः अस्ति, अयं परिपृच्छति इति शब्दः वस्तुतः परस्मैपदी अस्ति। इत्युक्ते क्रियापदमेतत् परस्मैपदी भवति। एतस्य अत्र अस्मिन् श्लोके आत्मनेपदीप्रयोगः कृतः। यतोहि पर्यपृच्छत इति अस्ति। पर्यपृच्छत् इत्यस्ति चेत् परस्मैपदीप्रयोगः इति वक्तुं शक्नुमः। किन्तु अत्र पर्यपृच्छत इत्यस्ति इति कारणेन आत्मनेपदीप्रयोगः भवति एषः। भवतु नाम। एवञ्च तं प्रष्टुम् आरब्धवान् कथमस्ति इत्येवम् आरम्भं करोति। आदौ पितुः विषये पृच्छति। पिता कथमस्ति इति पृच्छति। क्वनु ते भूत् पिता तात यदरण्यं त्वमागतः न हि त्वं जीवतस्तस्य वनमागन्तुमर्हसि। क्वनु ते अभूत् पिता तात यदरण्यं त्वमागतः न हि त्वं जीवतस्तस्य वनम् आगन्तुमर्हसि। भरतः इदानीम् एतस्यां स्थितौ अरण्यम् आगतः अस्ति इत्येतत् दृष्ट्वा रामः इदानीं शङ्कते। रामः शङ्कां करोति, सन्देहं प्राप्नोति। दशरथः कुशली अस्ति वा न वा इति रामस्य सन्देहः भवति अत्र। तदेव सः पृच्छति, क्वनु ते भूत् पिता तात यदरण्यं त्वमागतः। पिता क्व अभूत्? क्व अभूत् इत्युक्ते कुत्र अस्ति, कुत्र गतः अथवा कुत्र आसीत्। अभूत् इति वस्तुतः भूतकाले अस्ति। भूतकाले लुङ् लकारः इति यः लकारः अस्ति तस्मिन् एषः प्रयोगः भवति। भवति इत्यस्य लुङ् लकाररूपम् अभूत् इति। किन्तु वस्तुतः तात्पर्यं तु अस्ति इदानीं पिता कुत्र अस्ति इति।
पिता इदानीं क्व अस्ति, पिता इदानीं कुत्र अस्ति। तात्पर्यम् इदानीम् अस्मिन् लोके एव अस्ति वा अथवा लोकान्तरं गतवान् वा इति। किमर्थमेवम् अहं पृच्छन् अस्मि इत्युक्ते अन्यथा भवान् अत्र नागच्छति। पिता जीवति चेत् भवान् अत्र आगन्तुं उद्युक्तः न भवति। भवान् अत्र आगतः अस्ति इत्युक्ते किमपि तादृशम् अयोध्यायां प्रवृत्तम्। अतः वदतु, पिता कुत्र अस्ति, पितुः किं जातम्? क्वनु ते अभूत् पिता ताता, ताता इति भरतमुद्दिश्य सम्बोधनं करोति। वस्तुतः ताता इति तातः इति शब्दस्य पिता इत्यर्थः। तातः जनकः पिता इति एवम् एते समानार्थकाः शब्दाः भवन्ति। किन्तु ताता इति शब्दस्य कदाचित् भ्रातरमुद्दिश्य, कदाचित् पुत्रमुद्दिश्य, एवं वयं कदाचित् अस्माकं प्रादेशिकभाषासु अपि कुर्मः खलु। तद्वदेव तत् वाल्मीकेः काले तत्र यदा एषा भाषा अतीव सहजा आसीत् तदानीम् एतादृशाः प्रयोगाः अपि सहजतया भवन्ति स्म। अतः तात इति अत्र भरतमुद्दिश्य वदति, हे तात, पिता कुत्र, पितुः का स्थितिः, यदरण्यं त्वमागतः, यत् इत्युक्ते यस्मात् कारणात् इत्युक्ते अहम् इदानीम् एवम् एतत् किमर्थं पृच्छन् अस्मि इत्युक्ते, केन कारणेन पृच्छन् अस्मि इत्युक्ते त्वम् अरण्यमागतः, न हि त्वं जीवतस्तस्य वनम् आगन्तुम् अर्हसि। जीवतः तस्य, यदि सः जीवन् भवति, इतोपि सः जीवितः अस्ति चेत् भवान् वनं न आगमिष्यत्। आगन्तुं न अर्हसि इत्युक्ते वनागमने किमपि औचित्यं नास्ति। अत्र वनं प्रत्यागमने किमपि कारणं नास्ति। अतः भवान् प्रायः किमपि अहितकरं किमपि प्रवृत्तं तत् वक्तुं भवान् आगतः इति चिन्तयामि इति रामः वदति। अत्र रामोऽपि वस्तुतः एतत् ज्ञातुम् इच्छति, भरतः किं चिन्तयति, भरतस्य अन्तरङ्गे किमस्ति इति रामोऽपि ज्ञातुम् इच्छति। अतः सः एवं प्रश्नान् कुर्वन् अस्ति। चिरस्य बत पश्यामि दूरात् भरतमागतम्, दुष्प्रतीकमरण्येऽस्मिन् किं तात वनमागतः। अहमिदानीं भवन्तं चिरस्य पश्यामि। चिरस्य पश्यामि इत्युक्ते बहोः कालानन्तरं पश्यामि इति। चिरस्य इति यद्यपि षष्ठी अस्ति, सामान्यतः वयम् अस्माकं सामान्यव्यवहारे चिरात् पश्यामि अथवा चिरेण पश्यामि इति पञ्चमीम् अथवा तृतीयां प्रयुज्य वयम्, इत्युक्ते पञ्चमी विभक्त्यन्तम् अथवा तृतीया विभक्त्यन्तं रूपं प्रयुज्य वयं वाक्यं कुर्मः वस्तुतः। किन्तु अत्र चिरस्य इति षष्ठीविभक्तिप्रयोगः कृतः अस्ति। इत्युक्ते अत्रापि बहोः कालात् इत्येव तात्पर्यं। बहोः कालानन्तरं भवन्तं पश्यामि। एतत्तु सहजमेव, यतोहि भरतस्तु मातुलगृहे आसीत् इति कारणेन बहोः कालात् इत्युक्ते प्रायः बहुभ्यः वर्षेभ्यः रामः भरतं न दृष्टवान्। अतः चिरस्य बत इति एतद् अव्ययम्। एतत्तु तत्र अतीव सामान्यार्थे एव, इत्युक्ते विशिष्टं किमपि यदा वदामः तदानीम् एतस्य अव्ययस्य प्रयोगं कुर्वन्ति। बत इति एतत् किमपि क्रियापदम् अथवा अन्यत् नामपदं नास्ति, एतदेकम् अव्ययमस्ति। चिरस्य बत पश्यामि दूरात् भरतमागतं, दुष्प्रतीकं दूरात् आगतं भरतम् अहं पश्यामि। दुष्प्रतीकः इत्युक्ते तत्र अभिज्ञातुं न शक्यते इत्यर्थः। प्रतीकम् इत्युक्ते वस्तुतः चिह्नम् इत्यर्थः। दुष्प्रतीकम् इत्युक्ते भवतः लक्षणेन, इत्युक्ते भवतः स्वरूपेण भवन्तं ज्ञातुम् अतीव कष्टेन शक्नोमि अहम्। इत्युक्ते भवान् भरतः इति अतीव कष्टेन ज्ञातुं शक्नोमि। इत्युक्ते भवतः अभिज्ञानम् अतीव कष्टाय अस्ति, अतः भवान् दुष्प्रतीकः अस्ति। तादृशं दूरात् आगतं भवन्तम् अहं पश्यामि। दुष्प्रतीकम् अस्मिन् अरण्ये
किं तात वनमागतः अस्मिन् अरण्ये आगतं भवन्तं पश्यन्नस्मि किं तात वनमागतः किं वनमागतः इत्युक्ते किमर्थं वनमागतः इति तत्र अरण्यं प्रति भवान् किमर्थम् आगतवान् इति इदानीं पुनः पृच्छति कच्चिन्नु धरते तात राजा यत्त्वमिहागतः कच्चिन्नदीनः सहसा राजा लोकान्तरं गतः कच्चिन्नु धरते तात राजा यत् त्वमिहागतः इदानीं त्वम् इह आगतः त्वम् अत्र आगतः इति एतद् दृष्ट्वा मम इदानीं सन्देहः जायते कच्चित् तात कच्चित् राजा धरते खलु ताता इति अत्र पश्यन्तु तातः इति शब्दस्य वस्तुतः पिता इत्यर्थः किन्तु अत्र ताता इति सम्बोधनं भरतमुद्दिश्य कुर्वन् अस्ति तातः इति अत्र यद्यपि पिता इत्यर्थः तथापि अत्र दशरथमुद्दिश्य तातः इति शब्दः न प्रयुक्तः यतोहि तात इति अत्र सम्बोधनमस्ति सम्बोधनम् इदानीं कम् उद्दिश्य भरतमुद्दिश्य अतः राजा धरते खलु इति अत्र वाक्यम् इति अत्र प्रश्नः राजा धरते कच्चित् अत्र एतदपि ज्ञातव्यं कच्चित् इति अत्र शब्दः चकारद्वित्वम् अस्ति तत्र कश्चित् इति एतद् भिन्नं कश्चित् इत्युक्ते कोऽपि एकः इति तस्मिन् अर्थे कश्चित् इति शब्दः भिन्नः एव अत्र एषः शब्दः अस्ति कच्चित् इति एतदव्ययं खलु इत्यस्मिन् अर्थे इत्युक्ते राजा धरते कच्चित् इत्युक्ते राजा धरते खलु इति धरते इत्युक्ते जीवति इत्यर्थः धरति इति क्रियापदं प्रसिद्धमस्ति किन्तु तस्य यदि जीवति इत्यर्थे प्रयोगः क्रियते तर्हि धरते इति आत्मनेपदी प्रयोगः क्रियते एषः आर्षप्रयोगः नास्ति अस्माभिरपि कर्तुं शक्यते एषः प्रयोगः इत्युक्ते एवम् आत्मनेपदी प्रयोगं वयमपि कर्तुं शक्नुमः किन्तु अर्थः भवति जीवति इति धरति इत्युक्ते इदानीं वस्त्रं धरति इति एतस्मिन् अर्थे तु धरति इति परस्मैपदी प्रयोगः एव करणीयः किन्तु प्राणान् धारयति इत्युक्ते जीवति इत्यस्मिन् अर्थे धरते इति आत्मनेपदी प्रयोगः भवति अतः राजा धरते कच्चित् राजा धरते खलु इत्युक्ते राजा जीवति खलु इत्यर्थः इत्युक्ते अस्माकं पिता राजा दशरथः जीवन्नस्ति खलु यत् त्वमिह आगतः इत्युक्ते त्वम् इह आगतः इत्यनेन एते सन्देहाः जायन्ते कच्चिन्न दीनः सहसा राजा लोकान्तरं गतः सहसा इत्युक्ते झटिति अचानक इति तत्र हिंदी भाषायां यद्वदामः इत्युक्ते पूर्वसूचनां विना केनापि कारणेन आकस्मिकतया राजा दशरथः पुनः सः दीनः इत्युक्ते अत्यन्तं तत्र तस्य मनसापि दीनः शरीरेणापि दीनः इत्युक्ते दुर्बलः इदानीं तु सः वृद्धः जातः अस्ति इति कारणेन शरीरेणापि किञ्चित् दुर्बलः सञ्जातः मनसापि दीनः आसीत् इत्युक्ते अहं वनं प्रति आगच्छन् अस्मि इत्येतेन सः अतीव दुःखितः आसीत् अतीव सः अशक्तः आसीत् दुर्बलः जातः आसीत् मनसापि दुर्बलः जातः अतः दीनः सः सहसा इत्युक्ते झटिति लोकान्तरं गतः कच्चित् न लोकान्तरं गतः कच्चित् इति तत्र उच्यते कच्चित् न दीनः सः तत्र न इति अस्ति न इत्यस्य अत्र अन्वयः करणीयः इत्युक्ते लोकान्तरं न गतः खलु इति इत्युक्ते सः मरणं न प्राप्तवान् खलु इति तात्पर्यं लोकान्तरम् इत्युक्ते अन्यत् लोकम् अन्यः लोकः इत्यर्थः लोकान्तरम् इत्युक्ते लोकान्तरं गतः इत्युक्ते अन्यं लोकं गतः इत्यर्थः इत्युक्ते तस्य एषः सन्देहः आगतः
सः कदाचित् मृतः अपि स्यात् इति तदेव सः पृच्छति। अनन्तरं कच्चित् सौम्य नते राज्यं भ्रष्टं बालस्य शाश्वतं कच्चित् शुश्रूषे ताता पितुः सत्यपराक्रमः। इदानीं पुनः अन्यः कश्चन सन्देहः भवति रामस्य। इदानीम् एषः अत्र वनं प्रति आगतः इत्युक्ते कदाचित् तस्य राज्यं नष्टं वा इति। एतदपि भवितुमर्हति, यतोहि कदाचित् दशरथः दिवङ्गतः चेत् तदानीम् इदानीं राजा नास्ति तत्र अयोध्यायाम्, अतः वयं तस्य तत्र तद् राज्यं वशीकुर्मः इति कदाचित् अन्ये राजानः आक्रमणं कृत्वा राज्यं वशीकुर्युः, एषोऽपि सम्भवः अस्ति। अतः एषः प्रश्नः तस्य मनसि उदितः, भवतः राज्यं न नष्टं खलु, कच्चित् सौम्य, अत्र सौम्य इति सम्बोधनं करोति। एतद् अपरमेकं सम्बोधनं, यथा ताता इति सम्बोधनं क्रियते तथैव अत्र सौम्य इति। सौम्य इत्यपि एतदपि कदाचित् पुत्रमुद्दिश्य, कदाचित् भ्रातरमुद्दिश्य, कदाचित् शिष्यमुद्दिश्य, मित्रम् उद्दिश्य अपि प्रयोक्तुं शक्यते, एवं तादृशः शब्दः। कच्चित् सौम्य नते राज्यं भ्रष्टं बालस्य शाश्वतं बालस्य तव इत्युक्ते त्वम् इतोपि बालः इति चिन्तयित्वा कोऽपि आक्रमणं कृत्वा राज्यं न वशीकृतवान् खलु, तव राज्यं न भ्रष्टं खलु। कीदृशं राज्यं? शाश्वतं राज्यम्। अस्माकं राज्यं तु शाश्वतं। शाश्वतम् इत्युक्ते तत्र सार्वकालिकम् इत्युक्ते सर्वदा तत् सुरक्षितमेव भवति। एतत् राज्यं तु आबहोः कालात् अस्माकं वंशीयैः पाल्यते, इत्युक्ते सूर्यवंशीयैः रघुवंशीयैः आबहोः कालात् पाल्यते, अतः एतत् शाश्वतं राज्यमस्ति। एतादृशं राज्यं न नष्टं खलु, राज्यं न भ्रष्टं खलु। कच्चित् सौम्य नते राज्यं भ्रष्टं बालस्य शाश्वतं, यतोहि त्वं तु बालः, तेन कारणेन कदाचित् राज्यं न भ्रष्टं खलु इति। अनन्तरं कच्चित् शुश्रूषसे तात पितुः सत्यपराक्रम। हे सत्यपराक्रम, सत्यपराक्रमः इत्युक्ते यः वस्तुतः पराक्रमी अस्ति, सत्यः पराक्रमः यस्य सः। सत्यः इत्युक्ते निश्चितः, इत्युक्ते कदापि तस्य पराक्रमे कापि च्युतिः न भवति इति अर्थः। तादृशः सत्यपराक्रम इति तस्य सम्बोधनं। हे सत्यपराक्रम, पितुः शुश्रूषसे खलु इत्युक्ते पितुः शुश्रूषां करोषि खलु। पितुः इत्युक्ते पितुः शुश्रूषा इत्युक्ते आहत्य ज्येष्ठानां शुश्रूषा, विशेषरूपेण पितुः शुश्रूषां कुर्वन्नस्ति खलु इति पृच्छति। अनन्तरं कच्चित् दशरथो राजा कुशली सत्यसङ्गरः राजसूयाश्वमेधानाम् आहर्ता धर्मनिश्चितः। इदानीं पुनः दशरथस्य विषये प्रश्नं करोति। कच्चित् दशरथो राजा कुशली सत्यसङ्गरः राजा दशरथः कुशली कच्चित् कुशली खलु इति। कीदृशः सः? सत्यसङ्गरः। सत्यसङ्गरः इत्युक्ते सङ्गरः इत्युक्ते अत्र प्रतिज्ञा इत्यर्थः। सत्यसङ्गरः इत्युक्ते सत्यप्रतिज्ञः इत्युक्ते यः प्रतिज्ञां करोति चेत् तत् अवश्यं पालयति तादृशः। सत्यः सङ्गरः यस्य सः सत्यसङ्गरः, सत्यप्रतिज्ञः, तादृशः दशरथः कुशली खलु इति। पुनः कीदृशः सः? राजसूयाश्वमेधानाम् आहर्ता धर्मनिश्चितः। धर्मनिश्चितः, धर्मनिश्चितः इत्युक्ते धर्मविषये निश्चयवान्। धर्मविषयकः निश्चयः तस्य अस्ति, इत्युक्ते कः धर्मः कः अधर्मः इति एतस्य
सम्यक् निश्चयः तस्य अस्ति। इत्युक्ते निश्चितरूपेण सः धर्मं जानाति, एषः एव धर्मः, एषः अधर्मः इति सः निश्चयेन जानाति। तादृशः धर्मनिश्चितः। पुनः राजसूयाश्वमेधानाम् आहर्ता। राजसूययागस्य तथैव अश्वमेधयागस्य च आहर्ता अस्ति। आहर्ता इत्युक्ते कर्ता इति अर्थः अत्र। सामान्यतः प्राचीनप्रयोगः यागम् आचरति इति सामान्यतः न भवति। यागम् आहरति, यज्ञम् आहरति इति प्रयोगः भवति। यज्ञस्य आहर्ता इत्युक्ते कश्चित् यज्ञं कृतवान्। एषः कीदृशः इत्युक्ते एषः बहून् यज्ञान् कृतवान्, बहून् यागान् कृतवान् इति वक्तुम् एषः बहूनां यागानाम् आहर्ता अस्ति, एषः बहूनां यज्ञानाम् आहर्ता अस्ति इति प्रयोगं कुर्वन्ति। अत्रापि राजसूययागस्य आहर्ता, अश्वमेधयागस्य आहर्ता अस्ति। तादृशः दशरथः राजा कुशली खलु इति। दशरथस्तु एतान् सर्वान् यागान् कृतवान् इति तु वयं जानीमः। पुत्रकामेष्टिं कृतवान् तदपि जानीमः। राजसूयं कृतवान्, अश्वमेधं कृतवान्। प्रायः अत्र ये ये आगताः अस्मिन् रघुवंशे, अस्मिन् इक्ष्वाकुवंशे इति वा वक्तुं शक्यते, अथवा इतोपि समग्रतया वक्तव्यं चेत् सूर्यवंशे। अस्मिन् सूर्यवंशे ये ये राजानः आगताः ते सर्वेपि एतान् सर्वानपि यागान् कुर्वन्ति स्म। अतः इदानीम् एतमपि पृच्छन् अस्ति। राजसूयाश्वमेधानाम् आहर्ता धर्मनिश्चितः, तादृशः राजा कुशली खलु इति। स कच्चिद्ब्राह्मणो विद्वान् धर्मनित्यो महाद्युतिः, इक्ष्वाकूणामुपाध्यायः यथावत्तात पूज्यते। इदानीं दशरथविषये पृष्टवान्, ततः परं वसिष्ठस्य विषये पृच्छन्नस्ति। वसिष्ठः अस्ति कुलगुरुः। सूर्यवंशीयानां सर्वेषामपि राज्ञां कुलगुरुः अस्ति वसिष्ठः। तस्य सम्यक् पूजां कुर्वन् अस्ति खलु, इत्युक्ते तस्य सम्यक् सम्मानं सर्वदा कुर्वन् अस्ति खलु, सः सर्वदा भवता पूज्यते खलु इति पृच्छन् अस्ति। सः कच्चित् ब्राह्मणः विद्वान् धर्मनित्यो महाद्युतिः। तस्य वसिष्ठस्य विशेषणानि एतानि। ब्राह्मणः, ब्राह्मणः इत्युक्ते वेदाध्ययनं कृतवान्, वेदाध्ययनसम्पन्नः, विद्वान्, तथैव धर्मनित्यः, नित्यं धर्मानुष्ठानं यः करोति तादृशः। महाद्युतिः, द्युतिः इत्युक्ते अत्र तेजः, यस्य महत् तेजः अस्ति, यः तेजोवान् अस्ति, यः तेजस्वी अस्ति, तादृशः। महती द्युतिः यस्य सः महाद्युतिः। एतस्य विग्रहवाक्यं यदा वदामः तदा महती द्युतिः यस्य सः महाद्युतिः इत्येवं वयं विग्रहं वदामः। एवञ्च महाद्युतिः सः वसिष्ठः। इक्ष्वाकूणाम् उपाध्यायः, इक्ष्वाकूणाम् इत्युक्ते इक्ष्वाकुवंशीयाणाम्, इक्ष्वाकूणाम् उपाध्यायः इत्युक्ते कुलगुरुः। यथावत् तात पूज्यते, सः भवता पूज्यते खलु। यथावत्, यथावत् इत्युक्ते यथाविधि, पूर्वं यथा पूज्यते स्म। अस्माकं पिता दशरथः यथा पूजयति स्म, अथवा तस्य पिता अजः यथा पूजयति स्म, तस्य पिता रघुः यथा पूजयति स्म, एवं रीत्या वसिष्ठस्तु एते आबहोः कालात् तत्र कुलगुरुः अस्ति। अतः यथा सर्वदा सः पूज्यते, यथा सः पूर्वं पूज्यते स्म, तथा यथाविधि सः इदानीमपि भवतापि पूज्यते खलु इति वसिष्ठस्य विषये प्रश्नं करोति। इत्युक्ते इदानीं रामः एकैकस्य विषये पृच्छन्नस्ति। इदानीं कौसल्यायाः, सुमित्रायाः, कैकेय्याः इति एतासां तिसॄणां विषये पृच्छति। तात कच्चिच्च कौसल्या सुमित्रा च प्रजावती, सुखिनी कच्चिदार्या च देवी नन्दति कैकेयी। तात कच्चिच्च कौसल्या सुमित्रा च प्रजावती, क्रमेण स्वस्य मातरम् अनन्तरं सुमित्रां कैकेयीं च पृच्छति।
कौसल्या सुमित्रा च प्रजावती प्रजावती इत्युक्ते पुत्रवती इत्यर्थः अत्र प्रजावती इति शब्दस्य पुत्रवती इत्यर्थः प्रजा इत्यस्य पुत्रः अथवा पुत्री अपत्यम् इत्यर्थः प्रजा इत्यस्य पुत्रोऽपि भवितुमर्हति पुत्री अपि भवितुमर्हति अपत्यम् इत्यस्मिन् अर्थे एव प्रजा इति अपि शब्दः अस्ति अतः प्रजावती इत्युक्ते पुत्रवती पुत्रवती कौसल्या सुमित्रा च तथैव आर्या कैकेयी सुखिनी कच्चित् सुखिनी इत्युक्ते कौसल्या सुखिनी खलु सुमित्रा च सुखिनी खलु आर्या कैकेयी च देवी कैकेयी अपि सुखिनी खलु वस्तुतः देवी इति शब्दस्य इत्युक्ते प्राचीनकाले देवी इति ईकारान्त स्त्रीलिङ्गशब्दस्य प्रयोगं पट्टमहिषी इत्यस्मिन् अर्थे कुर्वन्ति स्म इत्युक्ते राज्ञः प्रमुखा पत्नी या अस्ति इत्युक्ते राज्ञा सह सिंहासने उपविष्टुम् अर्हा या भवति तामुद्दिश्य पट्टमहिषी इति पदं प्रयुज्यते स्म तस्मिन्नेव अर्थे देवी इति पदमपि प्रयुज्यते स्म इत्युक्ते महाराज्ञी इत्यर्थः तात्पर्यं महाराज्ञी इति देवी इत्यस्य इत्युक्ते कैकेयी दशरथस्य अत्यन्तं प्रिया आसीत् तिसृषु पत्नीषु कैकेयी एव दशरथस्य अत्यन्तं प्रिया इत्युक्ते दशरथस्य प्रियतमा आसीत् अतः तामुद्दिश्य एव वदन् अस्ति देवी इति अतः देवी आर्या कैकेयी अपि सुखिनी खलु नन्दति खलु नन्दति इत्युक्ते सन्तोषम् अनुभवति इत्यर्थः सापि नन्दति खलु इत्युक्ते सापि आनन्देन अस्ति खलु सापि अस्ति खलु इति कच्चिद्विनयसम्पन्नः कुलपुत्रो बहुश्रुतः अनसूयुरनुद्रष्टा सुकृतस्ते पुरोहितः क्षम्यतां सत्कृतस्ते पुरोहितः पुरोहितः कुलगुरुः भिन्नः किन्तु पुरोहितः भिन्नः अस्ति यतेषां पुरोहितः अन्यः कश्चित् भवति अहं तस्य नाम विस्मृतवान् इदानीं यतेषां रघुवंशीयानां पुरोहितः इदानीं नाम न स्मर्यते भवतु नाम यदा स्मरामि तदा वदामि तस्य विषये पृच्छन् अस्ति सः कीदृशः विनयसम्पन्नः अपि च कुलपुत्रः कुलपुत्रः इत्युक्ते अस्माकं कुले एव जातः इत्युक्ते अयोध्यायामेव जातः अतः कुलपुत्रः कुलम् इत्युक्ते वस्तुतः वंशः इत्यर्थः नास्ति कुलम् इत्युक्ते गृहम् इत्यर्थः इदानीं कस्मिन् कुले भवतः जन्म कस्मिन् कुले भवान् जातः अथवा सत्कुले जातः इत्यादि प्रयोगान् वयं कुर्मः खलु तत्र कुलम् इति शब्दस्य वस्तुतः अर्थः गृहम् इति इत्युक्ते कस्मिन् गृहे जातः इति तात्पर्यं भवति तत्र अतः कुलपुत्रः इत्युक्ते अस्माकं गृहे जातः इति कुलपुत्रः बहुश्रुतः इत्युक्ते विद्वान् इत्यर्थः बहूनि श्रुतानि यस्य सः बहुश्रुतः इति श्रुतम् इत्यस्य शास्त्रम् इत्यर्थः तर्हि बहूनि श्रुतानि यस्य सः बहुश्रुतः इत्युक्ते यः बहूनि शास्त्राणि अधीतवान् यः बहूनि शास्त्राणि जानाति बहूनां शास्त्राणां यः वेत्ता सः बहुश्रुतः सः तु विनयसम्पन्नः अनसूयुः इत्युक्ते असूयारहितः यः असूयति सः असूयुः इति असूयुः इति एकं कृदन्तं रूपं यः असूयति सः असूयति इत्युक्ते अन्येषां विषये ईर्ष्याम् अनुभवति अन्येषां प्रगतिं सोढुं न शक्नोति यः तादृशः असूयुः अनसूयुः इत्युक्ते तद्विपरीतः इत्युक्ते यः असूयाभावरहितः तादृशः अस्ति अस्माकं पुरोहितः अनुद्रष्टा इत्युक्ते यः अनुपश्यति सः अनुद्रष्टा इत्युक्ते अस्माकं गृहस्य
सर्वमपि वार्तां यः पश्यति तादृशः पुरोहितः ते सत्कृतः खलु इत्युक्ते तादृशः पुरोहितः त्वया सत्कृतः खलु इत्युक्ते भवान् तादृशस्य पुरोहितस्य सत्कारं भवान् सर्वदा करोति खलु इति पृच्छति। इति तत्र अयोध्यायां विद्यमानानां विविधानां जनानां विशेषरूपेण कुलगुरोः वसिष्ठस्य पितुः दशरथस्य अनन्तरं तिसॄणामपि मातॄणाम् अनन्तरं पुरोहितस्य एतेषां विषये एतेषां कुशलप्रश्नं करोति, एतेषां कुशलं पृच्छति भरतमुद्दिश्य। इतः परं भवान् एतत् कार्यं कुर्वन् अस्ति खलु इति अन्यानि कानिचन कार्याणि उद्दिश्य भरतं पृच्छति। तद्वयम् अग्रिमकक्षायां पश्यामः। इदानीं कस्यापि सन्देहः अस्ति चेत् प्रष्टुं शक्नुवन्ति। संस्कृतेन एव प्रष्टव्यमिति केनापि चिन्ता न करणीया, कदाचित् अन्यभाषयापि प्रष्टुं शक्नुवन्ति। उत्तरमहं संस्कृतेन वदामि। भवन्तः कदाचित् आङ्ग्लभाषया वा हिन्दीभाषया वा कन्नडभाषया वा तेलुगुभाषयापि प्रष्टुं शक्नुवन्ति। अहं कथञ्चित् अवगन्तुं शक्नोमि तेलुगुभाषां, किन्तु उत्तरम् अहं संस्कृतेनैव ददामि। नमस्ते महोदय। 11 श्लोकः पुरोहितस्य विशेषणपदम् अस्ति खलु, विनयसम्पन्नः, कुलपुत्रः, बहुश्रुतः, एतत् सर्वं पुरोहितस्य। सो अनुद्रष्टा दृष्टः न दृष्टा न अनुद्रष्टा अस्ति। अनुद्रष्टा इत्यपि पुंलिङ्गशब्दः एव। पुंलिङ्गे पुल्लिङ्गशब्दः वा? सत्यं सत्यं। द्रष्टा इति एतत् तृच् प्रत्ययान्तं, यथा द्रष्टा, श्रोता, वक्ता, कर्ता इति ऋकारान्तशब्दः एषः। सत्यं, द्रष्टृ इति ऋकारान्तपुंलिङ्गशब्दः, अतः द्रष्टा इति प्रथमाविभक्तौ एकवचने। अतः पुरोहितस्य विशेषणमेव। वामदेवः अस्ति खलु पुरोहितस्य नाम? वामदेवः वा? तदेव अहं तेषां पुरोहितः कः इति। वामदेवः वसिष्ठदेवः इति आगच्छति खलु। वामदेवः वसिष्ठस्य शिष्यः एव। पुरोहितोऽपि स एव स्यात्। अस्तु। पुरोहितः सुयज्ञः महोदय, वसिष्ठस्य पुत्रः सुयज्ञः। एवं वा? पाठान्तरे पश्यामि। अस्तु अस्तु, स्यात् तत्र सुयज्ञः भाष्ये नास्ति वा? स्यात् इति मन्ये। किमिति? अतः दत्ते भाष्ये स्यात् इति। अधः दत्ते भाष्ये स्यात्। अत्र विनयसम्पन्नः पुरोहितः असूयारहितः अनुद्रष्टा सकलसत्कर्मनिपुणः ते तव समवयस्कः पुरोहितः वसिष्ठपुत्रः सत्कृतः। वसिष्ठ सुयज्ञः इति। आम्, सुयज्ञः इति अत्र भाष्येऽपि दत्तमस्ति। एतदेव स्वीकुर्मः। सुयज्ञः इति तस्य वसिष्ठस्य पुत्रः स एव भवति। अस्तु महोदय, प्रथम श्लोके युगान्ते भास्करः निस्तेजः किमर्थं भवति इति।
तत्र वस्तुतः एतादृशम् उपमानं यदा वदन्ति तत्र कदाचित् पुराणस्य कापि कल्पना स्यात्। तत्र युगान्ते सूर्यस्य स्थितिः कीदृशी भवति इत्युक्ते सूर्यः निस्तेजः भवति अथवा सूर्यः प्रभारहितः भवति इति। तत्र पुराणे किं वदन्ति इति अहं न जानामि वस्तुतः। चाय बना सकते हैं। पृच्छामि कमपि यः पुराणस्य वेत्ता अस्ति तादृशं कमपि पृच्छामि, ज्ञातं चेत् अहं वदामि। अस्तु महोदय, पुनः मूर्ध्नि आघ्राय एतस्य वैशिष्ट्यं किं? किमर्थम् इत्युक्ते बहुवारम् एतद् वयं रामायणे शृणुमः। एतस्य वैशिष्ट्यं किम् इति? वैशिष्ट्यम् इति तथा किमपि वक्तुं न शक्यते। तत्र प्रेम्णः कश्चन प्रकारः, प्रेम्णः अभिव्यक्तिः तथा भवति। इत्युक्ते तत्र शिरसः आघ्राणं कृत्वा ललाटं चुम्बति खलु, ललाटं चुम्बति अथवा परिष्वङ्गं करोति, शिशुं अङ्के ललाटं आरोपयति। चुम्बति खलु, बालकं ललाटं ललाटं चुम्बति। तत् अत्र मूर्ध्नि आघ्राय इत्युक्ते शिरसः आघ्राणं कृत्वा इत्यर्थः। आघ्राणम् इत्युक्ते स्मेल्लिङ्ग्। तदेव बालानां कृते एतद् वदामि चेत् ते बहु हसन्ति, एतत् कीदृशम् अस्ति इति। No, actually they take the face near the head. That shows that there is a पश्यन्तु, एतत् मदपेक्षया भवत्यः मातरः एव सम्यक् वक्तुं शक्नुवन्ति। अहं तु अत्र पञ्चमे श्लोके दुष्प्रतीकम् इति अस्ति किल, तत्र अर्थम् अपशकुनम् इति एवम् अस्ति वा? अत्र तु न, यतो अत्र दुष्प्रतीकः इति भरतमुद्दिश्य उक्तमस्ति, अतः अपशकुनम् इति नास्ति। यतोहि अत्र भरतस्य विशेषणमस्ति तत्, अतः अत्र अपशकुनम् इति भवितुं नार्हति। अत्र तु दुष्प्रतीकम् इत्युक्ते दृष्ट्वा झटिति न ज्ञायते इति अर्थः। इत्युक्ते इदानीं कदाचित् यं वयं सर्वदा पश्यामः, इदानीम् उदाहरणार्थं सर्वदापि सः श्मश्रु वर्धयति, अथवा कश्चित् सर्वदापि शेव् करोति। कदाचित् सः वर्षानन्तरं कुत्रापि दृष्टः, सः शेव् न कृतवान्, श्मश्रु अस्ति तस्य, तदानीं श्मश्रु अस्ति इति कारणेन अभिज्ञातुमेव न शक्यते इत्यादि वयं वदामः खलु। प्रतीकम् इत्युक्ते तादृशम्, इत्युक्ते तस्य शरीरचिह्नं दृष्ट्वा तस्य अभिज्ञानमेव कर्तुं न शक्यते इति न, किन्तु दुष्प्रतीकम् इति कष्टेन अभिज्ञातुं शक्यते इति। अस्तु, धन्यवादः। महोदय, तत्र असूयते तत्र धातुः कः? असूयति, असूय इत्येव धातुः। आमाम्, असूय इत्येव धातुः। असूयति इति क्रियापदम्। तत्र अन्यः कोऽपि उपसर्गः अथवा तथा किमपि नास्ति, असूय इत्येव धातुः। असूयति, असूयति इत्यस्य वस्तुतः अर्थः गुणेषु दोषम् आविष्करोति इति। तत्र ईर्ष्या असूया इत्येतयोः मध्ये कश्चन भेदः अस्ति संस्कृते। ईर्ष्या इत्युक्ते अक्षमा इत्यर्थः। अक्षमा इत्युक्ते अन्यं सोढुं न शक्नोति इति। इदानीं सर्वत्र वदन्ति खलु इन्टालरेन्स् इति। तत्र इन्टालरेन्स् इत्यर्थे वस्तुतः ईर्ष्या इति संस्कृतशब्दः प्रयोक्तुं शक्यते। वयम् असहना इति वदामः, तदेव ईर्ष्या इति। असूया इत्यस्य अर्थः गुणेषु दोषाविष्करणम् इति। इत्युक्ते कश्चिदस्ति, तस्य बहवः गुणाः सन्ति,
तावन्तः गुणाः सन्ति चेदपि कश्चित् तत्र दोषमेव आविष्कर्तुम् इच्छति, कश्चित् तत्र दोषमेव अन्वेष्टुम् इच्छति। तादृशः स्वभावः यः अस्ति सः स्वभावः एव असूया इति उच्यते। अयं पुरोहितः तादृशः नास्ति इति अर्थः अनसूयुः इत्युक्ते। पुनः क्वा इत्युक्ते कुत्र इति अर्थः खलु? सत्यं, क्वा इत्युक्ते कुत्र इति। तदपि वयम् उपयोगं कर्तुं शक्नुमः वा अस्माकं तत्तु शक्नुमः। दैनन्दिनसम्भाषणे? तत्तु तद् भवान् क्व निवसति इति? अवश्यं शक्नुमः। भवान् क्व निवसति सम्यक् अस्ति वा वाक्यम्? आम्, सम्यक् सम्यक्, अस्तु, निश्चयेन प्रयोक्तुं शक्नुमः। अस्तु। यतोहि एतत्तु केवलम् आर्षप्रयोगः इति न, अस्माभिरपि प्रयोक्तुं शक्यते। भवान् क्व गच्छति, भवान् क्व निवसति, मम लेखनी क्व इत्युक्ते मम लेखनी कुत्र, अथवा मम युतकं कुत्र इति प्रष्टव्यं चेत् मम युतकं क्व इत्येवं वयं सामान्यव्यवहारेपि वक्तुं शक्नुमः। अस्तु महोदय, पुनः चिरस्य एतद् किमर्थम् अत्र उपयोगं कृतं? चिरात् इति किमर्थं न कृतम् इति प्रश्नः। अत्र तु विशिष्टं कारणं किमपि नास्ति। वस्तुतः षष्टिविभक्तिः केनापि नियमेन अत्र षष्टिविभक्तिः न भवति। सामान्यतः एतादृशसन्दर्भेषु चिरेण अथवा चिरात् इति प्रयोगं कुर्वन्ति। एषः कदाचित् आर्षप्रयोगः इत्येव स्वीकर्तुं शक्यते, यतोहि अत्र षष्टिविभक्तेः कोऽपि विशेषनियमः नास्ति। सहजतया प्रयुक्तमित्येव वक्तव्यम्, अथवा आर्षप्रयोगः इत्येव वक्तव्यं भवति। अत्र रामायणस्य वैशिष्ट्यं तदेव। वयं तत्र 24,000 सहस्राधिकान् आर्षप्रयोगान् द्रष्टुं शक्नुमः। अस्तु, तस्य एव किञ्चित् एकम् आवलिं करणीयं तदा। अव्ययमस्ति वा? किं चिरस्य इति अव्ययं वा इति वा? अव्ययम् अस्ति, अव्ययमिति नास्ति तत्र, यतोहि सर्वेष्वपि एतस्य प्रयोगः भवितुम् अर्हति। चिरं, चिरेण, चिराय, चिरात्, चिरस्य, चिरे। इत्यादि एवं अष्टमश्लोके सत्यसङ्ग्रह भवान् उक्तवान्। सङ्गर पुनः एव एकवारं वदतु। सङ्ग्रह इति अत्र प्रतिज्ञा इत्यर्थः। प्रतिज्ञा अथवा सङ्कल्पः, प्रतिज्ञा अथवा सङ्कल्पः इत्यर्थः। सत्यसङ्ग्रह इत्युक्ते यः सङ्कल्पं परिपूरयति, यः प्रतिज्ञां इत्युक्ते यस्य प्रतिज्ञा सत्या अथवा यस्य सङ्कल्पः सत्यः तादृशः। एतत् सर्वं प्रश्नं रामः एव करोति खलु? सर्वं रामः एव करोति। अन्तपर्यन्तमपि रामः एव प्रश्नमेव करोति। तस्य उत्तरं भरतः किं वदति इत्युक्ते, इदानीं भवान् एवं चिन्तयन् अस्ति, अहं राजा इति चिन्तयित्वा भवान् एतत् सर्वं पृच्छन् अस्ति। वस्तुतः अहं राज्यभारम् इतोपि न स्वीकृतवान्। भवन्तम् भवानेव तत्र राजा भवतु इति वक्तुम् अहम् आगतः इति अन्ते वदति भरतः। तावत्पर्यन्तं सः एवम् एकस्यानन्तरम् एकं प्रश्नान् पृच्छन् भवति। अतः अस्मिन् सर्गे सम्पूर्णतया रामस्य प्रश्नः एव, किन्तु तस्य प्रश्नेषु राजनीतिः आगच्छति। तत्र एवं करोति खलु इत्यस्य तात्पर्यं किं? वस्तुतः एवं करणीयम् इति। यदा सः प्रश्नं पृच्छति तदानीं वस्तुतः एवं करणीयम् इति तात्पर्यं भवति तस्य।
अस्तु महोदय। अस्तु अन्यत् किमपि अस्ति वा? इत्युक्ते प्रश्नाः सन्ति चेत् अग्रिमकक्षायामपि प्रष्टुं शक्नुवन्ति, चिन्ता नास्ति। अन्य कस्यापि प्रश्नः नास्ति चेत् वयं समापयितुं शक्नुमः। अस्तु महोदय। तर्हि शान्तिमन्त्रं वदामि, शान्तिमन्त्रम् उक्त्वा वयं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः महोदय। धन्यवादः। शुभरात्रि। शुभरात्रिः। शुभरात्रि। पुनः मिलामः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः महोदय। शुभरात्रिः। शुभरात्रिः। धन्यवादः महोदयः। धन्यवादः महोदयः।